रामस्कन्दं हनूमन्तं वैनतेयं मृकोदरं शयने च यस्मरे नित्यं दुःस्वप्नं तस्य नश्यति। रामस्कन्दं हनूमन्तं वैनतेयं मृकोदरं शयने च यस्मरे नित्यं दुःस्वप्नं तस्य नश्यति। रामस्कन्दं हनूमन्तं वैनतेयं मृकोदरं शयने च यस्मरे नित्यं दुःस्वप्नं तस्य नश्यति। रामस्कन्दं हनूमन्तं वैनतेयं मृकोदरं शयने च यस्मरे नित्यं दुःस्वप्नं तस्य नश्यति। रामस्कन्दं हनूमन्तं वैनतेयं मृकोदरं शयने च यस्मरे नित्यं दुःस्वप्नं तस्य नश्यति। रामस्कन्दं हनूमन्तं वैनतेयं मृकोदरं शयने च यस्मरे नित्यं दुःस्वप्नं तस्य नश्यति। रामस्कन्दं हनूमन्तं वैनतेयं मृकोदरं शयने च यस्मरे नित्यं दुःस्वप्नं तस्य नश्यति। रामस्कन्दं हनूमन्तं वैनतेयं मृकोदरं शयने च यस्मरे नित्यं दुःस्वप्नं तस्य नश्यति। रामस्कन्दं हनूमन्तं वैनतेयं मृकोदरं शयने च यस्मरे नित्यं दुःस्वप्नं तस्य नश्यति। रामस्कन्दं हनूमन्तं वैनतेयं मृकोदरं शयने च यस्मरे नित्यं दुःस्वप्नं तस्य नश्यति। रामस्कन्दं हनूमन्तं वैनतेयं मृकोदरं शयने च यस्मरे नित्यं दुःस्वप्नं तस्य नश्यति।